नमो नमः। दशमीकक्ष्यायाः मणिका संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं तृतीयपाठस्य ङ-भागं पठामः। अस्मिन् भागे वयं बहुव्रीहिसमासं पठामः। बहुव्रीहिसमासः इत्युक्ते किम्? बहुव्रीहिसमासः इत्युक्ते अन्यपदप्रधानः बहुव्रीहिसमासः इति। अर्थात् यस्मिन् समासे विग्रहपदद्वारा कस्यचित् अन्यपदस्य प्रधानतायाः बोधः भवति सः बहुव्रीहिसमासः इति कथ्यते। यथा पीतं क्षीरं येन सह पीतक्षीरः इति। अवधानेन पश्यन्तु, अत्र पीतम् अर्थात् पानं कृतम् इति, क्षीरम् अर्थात् दुग्धम् इति। पीतक्षीरः अर्थात् यः दुग्धं पीतवान् सः। यः दुग्धं पीतवान् सः कः? यः दुग्धं पीतवान् सः कश्चन बालः इति। बालः इति अन्यपदस्य बोधः येन इति पदेन भवति। अतः एव उक्तम् अन्यपदप्रधानः बहुव्रीहिः इति। बहुव्रीहिसमासस्य 6 भेदाः सन्ति। द्वितीयार्थबहुव्रीहिसमासः, तृतीयार्थबहुव्रीहिसमासः, चतुर्थ्यर्थबहुव्रीहिसमासः, पञ्चम्यर्थबहुव्रीहिसमासः, षष्ठ्यर्थबहुव्रीहिसमासः, सप्तम्यर्थबहुव्रीहिसमासः च इति। द्वितीयार्थबहुव्रीहिसमासः इत्युक्ते किम्? द्वितीयार्थबहुव्रीहिसमासः इत्युक्ते द्वितीयाविभक्त्यर्थे बहुव्रीहिसमासस्य प्रयोगः भवति इति। एवमेव तृतीयार्थ, चतुर्थ्यर्थ बहुव्रीहि आदीनाम् अपि प्रयोगः भवति। अधुना एतेषां भेदानाम् एकमेकम् उदाहरणं पश्यामः। द्वितीयार्थबहुव्रीहिसमासस्य उदाहरणं वर्तते प्राप्तम् उदकं यं सः प्राप्तोदकः अर्थात् ग्रामः। तृतीयार्थबहुव्रीहिसमासस्य उदाहरणं वर्तते पीतं दुग्धं यया सा पीतदुग्धा अर्थात् बालिका। चतुर्थ्यर्थबहुव्रीहिसमासस्य उदाहरणं वर्तते दत्तं धनं यस्मै सः दत्तधनः अर्थात् जनः इति। पञ्चम्यर्थबहुव्रीहिसमासस्य उदाहरणं वर्तते पतितानि पर्णानि यस्मात् सः पतितपर्णः अर्थात् वृक्षः। षष्ठ्यर्थबहुव्रीहिसमासस्य उदाहरणं वर्तते 10 आननानि यस्य सः दशाननः अर्थात् रावणः इति। अन्तिमं वर्तते सप्तम्यर्थबहुव्रीहिसमासस्य उदाहरणम् नीलम् उत्पलं यस्मिन् तत् नीलोत्पलम् अर्थात् सरः इति। अत्र 6 अपि भेदेषु विग्रहवाक्ये पदद्वयमपि प्रथमाविभक्त्यन्तं वर्तते। परन्तु अन्यपदस्य बोधकं यद् इति पदे पुल्लिङ्ग-स्त्रीलिङ्ग-नपुंसकलिङ्गविभक्तिभेदः दृश्यते। यथा यम् इति पदे द्वितीया विभक्तिः अस्ति, अतः द्वितीयार्थबहुव्रीहिसमासः इति कथ्यते। यया इति पदे स्त्रीलिङ्गतृतीया विभक्तिः अस्ति, अतः तृतीयार्थबहुव्रीहिसमासः इति
कथ्यते। एवमेव यस्मै इति पदे चतुर्थी विभक्तिः, यस्मात् इति पदे पञ्चमी विभक्तिः, यस्य इति पदे षष्ठी विभक्तिः, यस्मिन् इति पदे च सप्तमी विभक्तिः वर्तते। बहुव्रीहिसमासस्य समस्तपदानि अन्यपदार्थं प्रति विशेषणरूपेण प्रयुक्तानि भवन्ति। यथा ग्रामः अस्ति। कीदृशः ग्रामः अस्ति? प्राप्तोदकः ग्रामः अस्ति इति। अत्र ग्रामः इति अन्यपदस्य विशेषणं प्राप्तोदकः इति पदं वर्तते। अधुना एतानि उदाहरणानि पठामः। अत्र विग्रहवाक्यानि अपि च विग्रहवाक्यानां समस्तपदानि अपि प्रदत्तानि सन्ति। अत्र प्रथमं विग्रहवाक्यं वर्तते नीलम् उत्पलं यस्मिन् तत् इति। अत्र नीलम् उत्पलम् इति पदद्वयं वर्तते खलु। नीलम् इत्युक्ते नीलवर्णः, उत्पलम् इत्युक्ते कमलपुष्पम्। उत्पलं सरसि उत्पन्नः भवति, अतः यस्मिन् इति पदद्वारा सरः इति अन्यपदस्य बोधः भवति। अतः एव उच्यते अन्यपदप्रधानः बहुव्रीहिसमासः इति। समस्तपदे यं सः, येन सः, यस्य सः, यस्मिन् तत् इत्यादि पदानाम् अपि च पूर्वपदस्य विभक्तेः लोपः भवति। अर्थात् समस्तपदेषु विभक्तिः न दृश्यते। अतः अस्य समस्तपदं भवति नीलोत्पलम्, अर्थात् सरः इति। सरः इति पदं नपुंसकलिङ्गे वर्तते, अतः नीलोत्पलम् इति पदे अपि नपुंसकलिङ्गं वर्तते। एवमेव सर्वत्र अनुसरणीयम्। अग्रिमम् उदाहरणं वर्तते दत्तं धनं यस्मै सः दत्तधनः इति। दत्तधनः इति पदं विशेषणं वर्तते। दत्तधनः कः वर्तते? दत्तधनः कश्चन जनः वर्तते, अतः अत्र कोष्ठके जनः इति पदं लिखितम् अस्ति। अग्रिमम् उदाहरणं वर्तते पीतम् अम्बरं यस्य सः पीताम्बरः इति। पीतम् इत्युक्ते पीतवर्णः, अम्बरम् इत्युक्ते वस्त्रम्। पीतवस्त्रं कः धरति? पीतवस्त्रं विष्णुः धरति। अत्र विष्णुः इति अन्यपदं वर्तते। एवमेव बहूनि फलानि यस्मिन् सः बहुफलः, अर्थात् वृक्षः। पीतं दुग्धं येन सः पीतदुग्धः, अर्थात् बालः। पीतं दुग्धं यया सा पीतदुग्धा, अर्थात् बालिका। नीलम् उत्पलं यस्मिन् तत् नीलोत्पलम्, अर्थात् सरः। अस्माभिः स्मर्तव्यम् यत् यदि अन्यपदं पुल्लिङ्गे भवति तर्हि यद् तद् शब्दयोः प्रयोगः अपि पुल्लिङ्गे भवति। यथा बालः इति अन्यपदं पुल्लिङ्गे वर्तते, अतः येन सः इति शब्दयोः प्रयोगः अपि पुल्लिङ्गे वर्तते। यदि अन्यपदं स्त्रीलिङ्गे भवति तर्हि यद् तद् शब्दयोः प्रयोगः अपि स्त्रीलिङ्गे भवति। यथा बालिका इति अन्यपदं स्त्रीलिङ्गे वर्तते, अतः यया सा इति शब्दयोः प्रयोगः अपि स्त्रीलिङ्गे वर्तते। यदि अन्यपदं नपुंसकलिङ्गे भवति तर्हि यद् तद् शब्दयोः प्रयोगः अपि नपुंसकलिङ्गे भवति। यथा
सरः इति अन्यपदं नपुंसकलिङ्गे वर्तते। अतः यस्मिन् तत् इति शब्दयोः प्रयोगः अपि नपुंसकलिङ्गे वर्तते। मित्राणि, अधुना उदाहरणानि अनुसृत्य समस्तपदानि लिखामः। अत्र विग्रहवाक्यानि दत्तानि सन्ति। तेषां समस्तपदानि लिखामः। समस्तपदे येन सह, यस्मात् सह इत्यादि पदानां लोपः भवति। समस्तपदस्य लिङ्गनिर्णयः कोष्टके विद्यमानपदाधारेण करणीयः। प्रथमं विग्रहवाक्यं वर्तते कृतं भोजनं येन सह इति। कोष्ठके जनः इति पुल्लिङ्गपदं वर्तते। अतः समस्तपदमपि पुल्लिङ्गे भवति। कृतभोजनः इति। अग्रिमं विग्रहवाक्यं वर्तते पतितानि पर्णानि यस्मात् सह इति। कोष्टके वृक्षः इति पुल्लिङ्गपदं वर्तते। अतः अस्य समस्तपदं किं भवति? अस्य समस्तपदं पतितपर्णः इति भवति। अग्रिमं विग्रहवाक्यं वर्तते वीराः पुरुषाः यस्मिन् सह इति। कोष्ठके अत्र ग्रामः इति पुल्लिङ्गपदं वर्तते। अतः अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति वीरपुरुषः इति। अग्रिमं विग्रहवाक्यं वर्तते अधीतं व्याकरणं येन सह इति। कोष्ठके विद्वान् इति पुल्लिङ्गपदं वर्तते। अतः अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति अधीतव्याकरणः इति। एवमेव 10 आननानि यस्य सह इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति दशाननः इति। अधुना अधोलिखितानुच्छेदे भिन्नवर्णाक्षराणां समस्तपदानि रचयित्वा रिक्तस्थानि लिखामः। सहायकसूची अधः प्रदत्ता अस्ति। अत्र एकः अनुच्छेदः वर्तते। भिन्नवर्णाक्षरैः विग्रहवाक्यानि दत्तानि सन्ति। एतेषां विग्रहवाक्यानां समस्तपदानि लिखामः। अपि च समस्तपदानि रिक्तस्थाने पूरयामः। सहायतार्थम् अधः सहायकसूची अपि प्रदत्ता अस्ति। अनुच्छेदः एकदा सिद्धः अर्थः यस्य सः विहाराय नगरम् अगच्छत्। तत्र सः एकं रुग्णं दुर्बला दृष्टिः यस्य तं नरम् अपश्यत्। तस्य नतं पृष्ठं दृष्ट्वा सः अचिन्तयत्, किम् अहमपि एवमेव नतं पृष्ठं यस्य सः भविष्यामि? ततः सः उत्क्रान्तं जीवितं यस्य तं नरम् अपश्यत्। सः सारथिम् अपृच्छत्, अरे किमर्थं जनाः एनं मनुष्यं बद्ध्वा नयन्ति? सारथिः उवाच, भगवन्, अयं तु विगताः प्राणाः यस्य सः एव। गौतमः पृष्टवान्, भो, किम् अहमपि मरिष्यामि? सारथिः अवदत्, मरणं शीलं यस्य सः संसारः। गौतमः तद्दृष्ट्वा विरक्तः जातः इति। सहायतार्थं सहायकसूची एषा वर्तते। नतपृष्ठः, मरणशीलः, सिद्धार्थः, दुर्बलदृष्टिं, नतपृष्ठम्, उत्क्रान्तजीवितं, विगतप्राणः इति। मित्राणि,
प्रथमं विग्रहवाक्यम् अस्मिन् वाक्ये वर्तते। एकदा सिद्धः अर्थः यस्य सः विहाराय नगरम् अगच्छत् इति। अत्र विग्रहवाक्यं वर्तते सिद्धः अर्थः यस्य सः इति। विग्रहवाक्ये सिद्ध इति पदम् अस्ति। अतः सिद्ध इति पदयुक्तं सहायकसूच्यां समस्तपदं पश्यामः। अत्र सिद्धार्थः इति सिद्धपदयुक्तं समस्तपदं वर्तते। विग्रहवाक्ये यानि पदानि सन्ति तानि पदानि समस्तपदे अपि भवन्ति खलु। अतः सिद्धार्थः इत्येव समीचीनं पदं वर्तते। अतः रिक्तस्थाने सिद्धार्थः इति पदं पूरयामः। द्वितीयं विग्रहवाक्यम् अस्मिन् वाक्ये वर्तते। तत्र सः एकं रुग्णं दुर्बला दृष्टिः यस्य तं नरम् अपश्यत्। अत्र विग्रहवाक्यं किं वर्तते? अत्र विग्रहवाक्यं दुर्बला दृष्टिः यस्य तम् इति वर्तते। अस्य समस्तपदं किं भवति? अस्य समस्तपदं दुर्बलदृष्टिम् इति भवति। दुर्बलदृष्टिम् इति समस्तपदं सहायकसूच्याम् अपि वर्तते। अतः रिक्तस्थाने दुर्बलदृष्टिम् इति समस्तपदं पूरयामः। अग्रिमं विग्रहयुक्तं वाक्यं वर्तते। तस्य नतं पृष्ठं दृष्ट्वा सः अचिन्तयत् इति। नतं पृष्ठम् इति विग्रहवाक्यस्य समस्तपदं किं भवति? नतपृष्ठम् इति समस्तपदं भवति। अतः नतपृष्ठम् इति समस्तपदं रिक्तस्थाने लिखामः। अग्रिमं विग्रहयुक्तं वाक्यं वर्तते। किम्? अहमपि एवमेव नतपृष्ठं यस्य सः भविष्यामि इति। नतपृष्ठं यस्य सः इति विग्रहस्य समस्तपदं किं भवति? नतं पृष्ठं यस्य सः इति पदस्य समस्तपदं नतपृष्ठः इति भवति। यतोहि सहायकसूच्याम् अपि नतपृष्ठः इति दत्तम् अस्ति। अतः नतपृष्ठः इति पदं रिक्तस्थाने पूरयामः। अग्रिमं विग्रहयुक्तं वाक्यं वर्तते। ततः सः उत्क्रान्तं जीवितं यस्य तं नरम् अपश्यत् इति। उत्क्रान्तं जीवितं यस्य तम् इति विग्रहवाक्यस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति उत्क्रान्तजीवितम् इति। सहायकसूच्याम् अपि उत्क्रान्तजीवितम् इति पदं वर्तते। अतः रिक्तस्थाने उत्क्रान्तजीवितम् इति पदं पूरयामः। अग्रिमं विग्रहयुक्तं वाक्यं वर्तते। सारथिः उवाच भगवन् अयं तु विगताः प्राणाः यस्य सः एव इति। विगताः प्राणाः यस्य सः इति विग्रहवाक्यस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति विगतप्राणः इति। यतोहि विगतप्राणः इति पदं साहाय्यकसूच्याम् अपि वर्तते। अतः विगतप्राणः इति समस्तपदं रिक्तस्थाने पूरयामः। अग्रिमं विग्रहयुक्तं वाक्यं वर्तते। गौतमः पृष्टवान् भो किम् अहमपि मरिष्यामि? सारथिः अवदत् मरणं शीलं यस्य सः संसारः। मरणं शीलं यस्य सः इति विग्रहवाक्यस्य समस्तपदं किं भवति? अस्य समस्तपदं भवति मरणशीलः इति। यतोहि सहायकसूच्याम् अपि
मरणशीलः इति समस्तपदं वर्तते। अतः मरणशीलः इति पदं रिक्तस्थाने पूरयामः। मित्राणि, अधुना समस्तपदयुक्तः अनुच्छेदः एवं वर्तते। पश्यन्तु। एकदा सिद्धार्थः विहाराय नगरम् अगच्छत्। तत्र सः एकं रुग्णं दुर्बलदृष्टिं नरम् अपश्यत्। तस्य नतपृष्ठं दृष्ट्वा सः अचिन्तयत्, किम् अहमपि एवमेव नतपृष्ठः भविष्यामि? ततः सः उत्क्रान्तजीवितं नरम् अपश्यत्। सः सारथिम् अपृच्छत्, अरे, किमर्थं जनाः एनं मनुष्यं बद्ध्वा नयन्ति? सारथिः उवाच, भगवन्, अयं तु विगतप्राणः एव। गौतमः पृष्टवान्, भो, किम् अहमपि मरिष्यामि? सारथिः अवदत्, मरणशीलः संसारः। गौतमः तद्दृष्ट्वा विरक्तः जातः इति। अधुना अधोलिखितविग्रहाणां स्थाने समस्तपदानि लिखामः। अत्र विग्रहवाक्यानि दत्तानि। तेषां पुरतः समस्तपदानि लिखामः। चन्द्रः इव मुखम् इति विग्रहवाक्यस्य समस्तपदं भवति चन्द्रमुखम्। एषः कर्मधारयसमासः। चन्द्रः इव मुखम् यस्याः सा चन्द्रमुखी। अस्मिन् विग्रहवाक्ये यस्याः सा इति वर्तते खलु, अतः एषः बहुव्रीहिसमासः। पतितं पर्णम् इति विग्रहवाक्यस्य समस्तपदं भवति पतितपर्णम्। एषः कर्मधारयसमासः। पतितानि पर्णानि यस्मात् सः पतितपर्णः। एषः बहुव्रीहिसमासः। पीतम् अम्बरम् इति विग्रहवाक्यस्य समस्तपदं भवति पीताम्बरम् इति। एषः कर्मधारयसमासः। पीतम् अम्बरं यस्य सः पीताम्बरः इति। एषः बहुव्रीहिसमासः। वृक्षम् आरूढः इति विग्रहवाक्यस्य समस्तपदं भवति वृक्षारूढः इति। एषः कर्मधारयः समासः। आरूढः वृक्षः येन सह आरूढवृक्षः इति। एषः बहुव्रीहिसमासः। 10 आननानि इति विग्रहवाक्यस्य समस्तपदं भवति दशाननानि इति। 10 आननानि यस्य सः दशाननः इति। एषः बहुव्रीहिसमासः। कृतः अभिषेकः यस्य सः कृताभिषेकः इति। एषः बहुव्रीहिसमासः। कृतः अभिषेकः इति विग्रहवाक्यस्य समस्तपदं भवति कृताभिषेकः इति। एषः कर्मधारयसमासः। मित्राणि, एतावता अस्माभिः अधीतम् यत् अन्यपदप्रधानः बहुव्रीहिः समासः। अर्थात् यस्मिन् समासे विग्रहपदद्वारा कस्यचित् अन्यपदस्य प्रधानतायाः बोधः भवति सः बहुव्रीहिसमासः इति कथ्यते। यथा पीतं क्षीरं येन सह पीतक्षीरः इति। बहुव्रीहिसमासस्य 6 भेदाः सन्ति। द्वितीयार्थबहुव्रीहिसमासः, तृतीयार्थबहुव्रीहिसमासः, चतुर्थ्यर्थबहुव्रीहिसमासः, पञ्चम्यर्थबहुव्रीहिसमासः, षष्ठ्यर्थबहुव्रीहिसमासः, सप्तम्यर्थबहुव्रीहिसमासः च इति। समस्तपदे यं सः, येन सः, यस्य सः, यस्मिन् तत्
इत्यादिपदानाम् अपि च पूर्वपदस्य विभक्तेः लोपः भवति। बहुव्रीहिसमासस्य समस्तपदम् अन्यपदस्य विशेषणं भवति इति। अनेन सह तृतीयाभ्यासस्य षष्ठः भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।